ओम श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्तिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्ययाथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र लकारार्थप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे तत्र वयं सर्वादौ सूत्रं पठितवन्तः हशश्वतोर्लङ् च इति। अस्य सूत्रस्य अर्थः यद्यपि विगतपाठे एव इदं सूत्रम् आरब्धमासीत्, परन्तु गतपाठे अस्य अर्थः उदाहरणादिकञ्च दृष्टम्। अर्थः दृष्टः अनयोः नाम हशश्वतोः उपपदयोः लिड् विषये लङ् स्यात्, चात् लिट् इति तत्र उक्तम्। ततः उदाहरणद्वयं क्रमशः दृष्टम्। इति ह अकरोच्चकार वा, शश्वत् अकरोच्चकार वा। वस्तुतः इति उदाहरणे प्रथमे उदाहरणे अत्र अन्तर्भावनीयमेव इति निर्बन्धः नास्ति। अतः ह अकरोच्चकार वा इति, अपि च शश्वत् अकरोत् चकार वा इति च तत्र अस्माभिः उदाहरणं प्रकृते द्रष्टुं शक्यम्। अस्तु, ततः प्रश्ने चासन्नकाले इति सूत्रं पठितं। तत्र सूत्रस्य अर्थः दृष्टः यत् प्रश्नः अत्र प्रष्टव्यः, विषयः कश्चन ग्राह्यः, ततः आसन्नकाले पृच्छ्यमाने अर्थे लिड् विषये लिङ् लिटौ स्तः इति। अगच्छत् किं, जगाम किम् इति उदाहरणं दृष्टम्। अनासन्नार्थः यदि भवति तर्हि तु कंसञ्जघान इति लिडेव भवति इति तत्र उक्तम्। ततः लट् स्मे इति अग्रिमं सूत्रम् अस्माभिः पठितं। नाम स्म इति उपपदे सति तत्र लिटोपवादः लिडर्थे नाम भूतार्थे अनद्यतनं भूतार्थे परोक्षे च तत्र लट् भवति इति। यजति स्म युधिष्ठिरः इति तत्र दृष्टम्। ततः अपरोक्षे च इति अग्रे अस्माभिः सूत्रं दृष्टम्। अस्य सूत्रस्य अर्थः दृष्टः भूतानद्यतने लट् स्यात् स्म योगे इति अर्थः दृष्टः। एवं स्म पिता ब्रवीति इति च उदाहरणं तत्र दृष्टं। तदनन्तरं ननौ पृष्ठप्रतिवचने इति सूत्रं पठितं। सूत्रस्य अर्थः तत्र ननु इति उपपदे सति अनद्यतने परोक्षे नैव भूते लट् स्यात् इति उक्तं। तत्र अनद्यतने इति तु न सम्बध्यते इत्युक्तम्, अनद्यतने परोक्षे इति निवृत्तम् इत्युक्तम्। ततः अकार्षीः किं ननु करोमि भोः इति तत्र लड्युक्तम् उदाहरणं दृष्टम्। ततः अग्रिमं सूत्रम् अस्माभिः पठितं नन्वोर्विभाषा इति। न शब्दे नुशब्दे च लड् वा स्यात् इति अग्रिमं सूत्रं, तस्य अर्थः च दृष्टः। अकार्षीः किं न करोमि नाकार्षम् इति। लडपि भवति पक्षे, लुङ् अपि भवति, भूतद्योतकः। अहन्नु करोमि अहन्वकार्षम्, अहन्नु करोमि इति लटि, अहन्वकार्षम् इति लुङि च रूपद्वयम् अत्र दृष्टं, यतः प्रकृते लट् विकल्पेन भवति अतः। तदनन्तरम् अग्रिमं सूत्रम् अस्माभिः पठितं पुरिलुङ् चास्मे इति। तत्र सूत्रस्य अस्य अर्थः दृष्टः पुराशब्दयोगे भूत अनद्यतने विभाषा लुङ् स्यात्, लुङ् चा लट् न तु स्म योगे इति पठितम्। अत्र अनद्यतनग्रहणं मण्डूकप्लुत्या अनुवर्तते, तच्च व्याख्यानादेव, यतः लक्ष्याणि तथा अपेक्षितानि भवन्ति इति कृत्वा। ततः उक्तं पक्षे यथा प्राप्तं
तदनन्तरं वसन्तीः पुरा छात्राः अवात्सूः अवसन् ऊषुर्वा इति उदाहरणानि उक्तानि। ततः दलप्रयोजनं दृष्टम् अस्मे किं यजति स्म पुरा इति। ततः भविष्यतीत्यनुवर्तमाने नाम इदानीं द्वितीयपादस्थाः केचन विशेषाः उक्ताः इदानीं तृतीयाध्यायस्य तृतीयपादस्थाः विशेषाः वक्तुम् आरब्धाः इत्युक्तं। तत्र यावत् पुरा निपातयोर्लट् इति तत्र सूत्रं पठितं। नाम यावत् अपि च पुरा इति द्वयं निपातत्वेन यदा प्रयुङ्क्ते तदा एतद्योगे लट्लकारः भवति। यावत् भुङ्क्ते पुरा भुङ्क्ते कस्मिन् अर्थे भविष्यतः अर्थे इति। निपातौ एतौ निश्चयं द्योतयतः निपातयोः किं यावत् दास्यते तावत् भोक्ष्यते इति तत्र प्रत्युदाहरणविचारः अपि कृतः। किञ्च प्रत्युदाहरणत्वेन उदाहरणान्तरमपि दृष्टं करणभूतया पुरा यास्यति। अत्र तु पुरा इति अव्ययं नास्ति, परन्तु पुर इत्येतस्य तृतीया एकवचनान्तं वर्तते इति भावः। ततः अग्रे विभाषा कदाकर्ह्योः इति सूत्रम् अस्माभिः पठितम्। अस्य सूत्रस्य तत्र अर्थः दृष्टः। यत् भविष्यतः अर्थे कदा कर्हि इत्यनयोः योगे सति लट् विकल्पेन भवति। कदा कर्हि वा भुङ्क्ते भोक्ष्यते भोक्ता वा इति अर्थः तत्र दृष्टः। तदनन्तरम् अस्माभिः किं वृत्ते लिप्सायाम् इति सूत्रं पठितुम् आरब्धं। गतसूत्रे अस्य पदपरिचयः अपि च तत्र नाम किं वृत्त इति शब्दस्य अर्थः कः इत्येतस्मिन् विषये ईषदिव आरब्धं। विशेषेण तु द्रष्टव्यं वर्तते, सूत्रार्थोऽपि अस्य द्रष्टव्यः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। विभाषा कदाकर्ह्योः भविष्यति लड्वा स्यादिति शेषपूर्णं लडभावपक्षे लुट् लृटौ यथा प्राप्तं तदाह कदाकर्हि वा भुङ्क्ते भोक्ष्यते भोक्ता वेति न च कर्हि योगे लडभावपक्षे लुडेवोचितः न तु लट् अनद्यतने ऋह्लन्यतरस्याम् इति ऋह्लन्त कर्हि योगविरोधादिति वाच्यं दृढुदाहरणस्य कदा योगमात्रविषयत्वादित्याहुः। किं वृत्ते लिप्सायां किं शब्देन वृत्तं निष्पन्नं किं वृत्तम् इत्यभिप्रेत्य आह इति एतावत्पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे द्वितीयः पाठः अस्य लकारार्थप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे लकारार्थप्रकरणस्यास्य तृतीयः पाठः आरब्धो भवति। किं वृत्ते लिप्सायाम् इति सूत्रमेव इदानीमग्रे पठ्यते। तत्र व्याख्यात्र उच्यते विभक्त्यन्तमिति। मूले उक्तं खलु किं वृत्तं विभक्त्यन्तं। किं वृत्तं नाम किं शब्देन वृत्तम् अथवा किमा वृत्तं। किम् इत्येतस्य प्रकृतेः अनुकरणं क्रियते चेदपि एवं वक्तुं शक्नुमः। किमा वृत्तम् एवं खलु। अतः प्रकृते तत्र किम् इति शब्दद्वारा अथवा किम् इति शब्दस्य आलम्बनेन यः शब्दः सम्पन्नः भवति, यत् पदं सम्पन्नं भवति, नाम तत्र प्रकृतिभूतः किम् इति शब्दः अपेक्षितः। किम् इति शब्दतः प्रत्ययविधानं कृत्वा बहुविधानि रूपाणि अस्माभिः साध्यन्ते। यथा कं, किं, का, डत्र प्रत्ययं कुर्मः, कतरं, डतमच् प्रत्ययं कुर्मः, कतमम् इत्यादयः शब्दाः साध्यन्ते। अतः किम् इति प्रकृतिभूतात् शब्दात् यानि पदानि तत्र निर्मितानि भवन्ति तेषां पदानां नाम तत्पदयोगे
तत्र लिप्सार्थः यदि गम्यमानः भवति तदा विकल्पेन लट् प्रत्ययः भवति भविष्यतः अर्थे इति सूत्रस्य अर्थः पक्षे यथा यथं भविष्यतः अर्थे ये लकाराः विहिताः वर्तन्ते यथा लुट् अथवा लृट् ते अपि लकाराः भवन्ति इति भावः। समीचीनम्। इतोपि स्पष्टता अनुपदमेव अग्रे उदाहरणेषु भविष्यति। समीचीनं। ततः व्याख्याता कथयति लड्वेति मूले उक्तं लड्वा कथयति लडभावे तु लुड् लृटौ यथा प्राप्तं नाम लुड् लिटौ यथा प्राप्तं भवतः इति। सम्यक्। यतः लुट् भविष्यसम्बन्धः भविष्यता सम्बद्धः लकारः, लृट् इत्यपि भविष्यता सम्बद्धः लकारः वर्तते अतः। समीचीनं। ततः अग्रे कथयति किं वृत्तशब्देन विभक्त्यन्त डतरडतमान्तानामेव ग्रहणमिति वृत्तिः। एवं खलु वृत्तिग्रन्थे तु डतरडतमान्ताः एव अत्र विभक्त्यन्ताः ग्राह्याः। किं वृत्तं विभक्त्यन्तम् इति मूले यदुक्तं तत्र डतरडतमान्ताः एव ग्राह्या इति वृत्तिकारः कथयति। तथा नास्ति, भाष्याभिप्रायः तथा नास्ति इति अग्रे कथयिष्यते। विभक्त्यन्तं नाम तस्य पदत्वं जातं स्यात्, पदत्वं च विभक्तौ सत्यामेव सम्भवति। कथयति तेन कदादियोगे भविष्यति लट्। एवं खलु किमुक्तं पूर्वं किं वृत्तशब्देन विभक्त्यन्त डतरडतमान्तानामेव ग्रहणमिति वृत्तिः। तेन कदादियोगे भविष्यति लट्। एवमेव तेन कदादियोगे भविष्यति अर्थे लट् भवति। परन्तु वृत्तिकारमतं यदि स्वीकुर्मः तदा कदा इत्यस्य तत्र ग्रहणं न स्यात् खलु। कदादियोगे भविष्यति लट् नाम भविष्यति लडेव स्यात्, पक्षे लृट् न स्यात् इति विवक्षा। परन्तु किं वृत्ते लिप्सायाम् इत्यनेन किं वृत्तशब्देन यदि, एवं खलु भवन्तः चिन्तयन्तु, किं वृत्तशब्देन यदि वृत्तिकारमते डतरडतमान्ताः एव गृह्येरन् तर्हि कदा इत्येतस्य तु ग्रहणं न स्यादेव। यतः कदा इत्यत्रापि किम् इति शब्दः एव वर्तते खलु। अस्य च विभक्त्यन्तं न भवति इति नास्ति, अव्ययानामपि विभक्त्यन्तं भवत्येव खलु। अग्रे कथयति यद्वृत्तान् नित्यमिति सूत्रभाष्यरीत्या तु किं वृत्तानां सर्वेषामपि कदेत्यादीनामपि ग्रहणम् इत्युक्तम्। अतः गतपङ्क्तिः या अत्र अस्ति व्याख्यातुः तत्र नकारः योजनीयः, न शब्दः योजनीयः निषेधपरकः इति अहं चिन्तयामि। तेन कदादियोगे भविष्यति न लट् इति मम भाति। यदि अहम् अत्र अन्यथा अवगतवान् स्याम् तर्हि भवद्भिः सुधीभिः श्रोतृभिः इदं परिष्कार्यमिति प्रार्थये। अस्तु। यतः भाष्यस्थपङ्क्तिः अपि अस्ति खलु अग्रे किं यद्वृत्तान् नित्यम् इति सूत्रभाष्यरीत्या तु किं वृत्तानां सर्वेषामपि कदेत्यादीनाम् अपि सर्वेषां कदेत्यादीनाम् अपि ग्रहणं भवति इत्युक्तं। तथा चेत् गतपङ्क्तिः तत्र युज्यते। परन्तु तत्र तेन कदादि तेन नाम केन वृत्तिग्रन्थे विवेचनेन अथवा एवम् उक्तत्वात्। तथा चेत् तत्र न इति योजनीयमेव। कदादियोगे भविष्यति न लट् इति तत्र वक्तव्यं स्यात्। अस्तु। अग्रे उदाहरणम् अधुना पश्यामः। तत्र कङ्कतरं कतमं वेति मूले अस्ति खलु। कङ्कतरं कतमं वा भोजयसि। पश्यन्तु लट् अस्ति। कं भोजयसि, कतमं भोजयसि, कतरं भोजयसि, कतमं भोजयसि। कतरं कतमम् इत्यादीनां भवन्तः अर्थं जानन्ति एव। वा बहुनां जातिपरिप्रश्ने डतमच किं यत्तदोः निर्धारणे द्वयोरेकस्य डतृच् इति सर्वं तद्धितेषु विस्तरेण पठितमस्ति। एवं खलु कथयति व्याख्यातः क्षुधितम् अन्नलिप्सुम् इति शेषः। नाम अत्र
कं कतरं कतमम् इत्यादीनां विशेष्य पदम् अन्नलिप्सुः द्वितीयान्तमत्र निवेशनीयम् इति भावः। नाम कं क्षुधितम् अन्नलिप्सुं भोजयसि लटः पक्षे, कं क्षुधितम् क्षन्तव्य इदानीं डतरजन्तपक्षे, कतरं डतरजन्तः लटः च पक्षे, कतरं क्षुधितम् अन्नलिप्सुं भोजयसि, कतमं क्षुधितम् अन्नलिप्सुं भोजयसि। सम्यक् इति एवम् उदाहरणानि अत्र ज्ञेयानि। समीचीनं। ततः अग्रे पक्षे नाम लटः अभावपक्षे यथा यथं लृटः विषये ये लकाराः तेऽपि प्रवर्तन्ते इति भावः। अतः भोजयिष्यसि, भोजयितासि वा इत्यपि मूले उक्तं वर्तते। मध्यमपुरुषः एव प्रयोक्तव्यः इति नास्ति। अपि च कङ्कतरं कतमम् इत्यादिषु इत्यत्रापि तत्र एकवचनमेव प्रयोक्तव्यम् इत्यपि नास्ति। सम्यक्। तत्र कतरौ कतमौ अथवा कतरान् कतमान् वा भोजयसि अथवा कान् भोजयसि इति, अथवा पुल्लिङ्गे एव ग्राह्यम् इत्यपि नास्ति। वयं स्त्रीलिङ्गे अथवा तद्भिन्नलिङ्गे अपि प्रयोक्तुं शक्नुमः। एवं खलु। ततः अग्रे अस्मिन् सूत्रे तु एतावानेव अत्र विशेषः भवति। मूले सत्यं मूले दलकृत्यम् अस्ति खलु, तत् पठामः। तद् व्याख्यात्रा नोक्तम् अविशेषात्। वयं तु पश्यामः। लिप्सायां किं कः पाटलिपुत्रं गमिष्यसि, एवं खलु। अत्र अन्नलिप्सुः नाम गतेषु उदाहरणेषु क्षुधितः अन्नलिप्सुः, तस्य लिप्सा अस्ति भोजने। तद्वत् प्रकृते लिप्सा प्रसङ्गः नास्ति। पाटलिपुत्रं गमिष्यति, एवं खलु। अत्र लिप्सार्थः नास्ति इति कृत्वा लडपि न भवति। सामान्यतया तस्य गमनमस्ति, कार्यमस्ति, अतः तेन गन्तव्यमस्ति। लिप्सा नास्ति अत्र, लिप्सार्थः नास्ति अत्र। लब्धुम् इच्छा लिप्सा, एवं खलु इति कश्चन विशेषः अत्र वर्तते। इदानीम् अग्रे अग्रिमं सूत्रं वयं पश्यामः। सूत्रमस्ति लिप्स्यमानसिद्धौ च इति। तत्र लिप्स्यमानसिद्धौ सप्तमी विभक्तेः एकवचनान्तम् इदं भवति। सम्यक्। ततः च इति तु तत्र अव्ययपदं भवति। सम्यक्। तत्र प्रकृतसूत्रं प्रति किं किम् अनुवर्तते इति द्रष्टव्यम्। तत्र विभाषा कदाकर्ह्योः इत्यस्मात्, अपि च लट् यावत् पुरानिपातयोर्लट् भविष्यति गम्यादय इत्यतः भविष्यति, धातोः प्रत्ययः परश्च, एते अत्र अनुवर्तन्ते। सम्यक्। अत्र व्याख्याता कथयति लड्डुवेति। मूले पश्यामश्चेत् लिप्स्यमानेन अन्नादिना लिप्स्यमानसिद्धौ इति अस्ति खलु। तर्हि लिप्स्यमानसिद्धौ इत्यत्रापि विग्रहः ज्ञेयः। लिप्स्यते प्राप्तुम् इष्यते यत् तत् लिप्स्यमानं। लिप्स्यमानेन सिद्धिः
लिप्स्यमानसिद्धिः एवं खलु। तस्यां लिप्स्यमानसिद्धौ, अतः विग्रहः अवधानेन द्रष्टव्यः, ततः प्रकृते अपेक्षितः सूत्रार्थोऽपि लभ्यते। सम्यक्। किं कथयति? लिप्स्यमानसिद्धौ नाम किं कथयति अग्रे? लिप्स्यमानेन अन्नादिना स्वर्गादेः सिद्धौ, सम्यक्, स्वर्गादेः सिद्धौ गम्यमानायां भविष्यति लड् वा स्यात्। भविष्यतः अर्थे लट् इति विकल्पेन भवति। पक्षे भविष्यतः अर्थे अन्ये ये लकाराः भवन्ति, अस्माभिः पठिताः भवन्ति, ते अत्र भवन्ति इति भावः। सम्यक्। ततः व्याख्याति लड् इति पक्षे यथा प्राप्तं, यथा प्राप्तं नाम तदेव अधुनैव उक्तम्। अग्रे गच्छति। लिप्स्यमानसिद्धौ लिप्सायाः सत्त्वे अपि अकिंवृत्तार्थमिदम् इति मत्वा उदाहरति। नाम लिप्सायाः सत्त्वं वर्तते अत्र, किंवृत्ते लिप्सायाम् इति अस्ति। लिप्सा सत्त्वम् अत्र वर्तते, तथापि किमर्थम् इदं सूत्रम् इत्यर्थः इति चेत् अकिंवृत्तार्थं। पूर्वं तु किंवृत्ते लिप्सायाम् इत्युक्तं, प्रकृते अकिंवृत्तार्थम् इदं सूत्रम् अत्र अपेक्षितम् इति मत्वा उदाहरति, उदाहरणं प्रस्तौति। सम्यक्। तत्र योन्नमिति मूले पश्यन्तु। योन्नं ददाति दास्यति दाता वा, स स्वर्गं याति यास्यति याता वा, एवं खलु। तर्हि अन्नादिना कथं स्वर्गसिद्धिः भवति? नाम अन्नदानविशेषः इति भावः। दानं कुर्मः चेत् स्वर्गप्राप्तिः भवति एव खलु। स्वर्गः नाम सुखप्राप्तिः। दानकरणेन आत्मनः आत्मनः समीपं ये विकाराः धावन्ति ते नष्टाः भवन्ति, अन्तः सत्त्वगुणस्य आधिक्यं जायते, पुण्यार्जनं भवति। पुण्यार्जनं यस्य भवति सः मोक्षभाक् भवति इति। मोक्षप्राप्तिरेव स्वर्गः खलु। अस्तु, अग्रे योन्नमिति कथयति। यः अन्नं ददाति सः स्वर्गं याति। यः अन्नं दास्यति सः स्वर्गं यास्यति, यः अन्नं दाता सः स्वर्गं यातेति अन्वयः। नाम अत्र लकारत्रयात्मकम् एकमेव नाम एकेनैव वाक्येन उदाहरणम् उक्तं वर्तते। वस्तुतः त्रीणि वाक्यानि अत्र भवन्ति इति भावः। योऽन्नं ददाति सः स्वर्गं याति, योऽन्नं दास्यति सः स्वर्गं यास्यति, यः अन्नं दाता सः स्वर्गं याता वा इति प्रकृते लिप्स्यमानसिद्धौ गम्यमानायाम् एते त्रयः लकाराः अवगन्तव्याः। अर्थस्तु भविष्यत एव सर्वत्रापि। सम्यक्। भविष्यति लडपि भवति इति विशेषः। समीचीनं। ततः अग्रिमं सूत्रम् अधुना पश्यामः। सूत्रं वर्तते लोडर्थलक्षणे च, मूलेपि अस्ति, व्याख्यायामपि अस्ति। सम्यक्। तत्र लोडर्थलक्षणे इति सप्तम्यन्तं प्रथमं पदं सूत्रस्य अस्य भवति। च इति अव्ययपदं भवति। लोडर्थलक्षणे अस्य विग्रहः ज्ञेयः। लोटः अर्थः लोडर्थः खलु। कः लोटः अर्थः पठितः? लोट् च इति सूत्रे पठितः खलु। विधिनिमन्त्रणामन्त्रणाधीष्ट इति तत्र अनुवर्तन्ते इति उक्तं खलु। एवं खलु। सः प्रैषादिः नाम प्रैषादि नाम प्रेरणादिः इति भावः। विद्यादिः विधिः सम्प्रेषण विधिः प्रेरणं, विधिः निमन्त्रणम्, आमन्त्रणम्, अधीष्ट, एवं खलु।
इति सः प्रेरणविशेषः। अतः तत्र प्रैषादिषि इति उच्यमानं वर्तते प्रकृते व्याख्यायां, सूत्रव्याख्यायामपि। प्रेरणम् इति न वक्तव्यं, प्रवर्तनम् इति वक्तव्यम्। अतएव तत्र उच्यते खलु प्रवर्तनाय लिङ् इत्येव सुवचम् इति दीक्षितः तत्र कथयति। नाम तादृशप्रवर्तनं प्रैषविशेषः, प्रैषशब्दविशेषेण अत्र उच्यमानं वर्तते इति भावः। अस्तु, कथयति व्याख्याता कथयति लोडर्थः प्रैषादिरिति मूले उक्तं खलु लोडर्थः प्रैषादिः कथं व्याख्याता कथयति विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनेषु इत्यनुवृत्तौ लोट च इति लोड्विधानादिति भावः। विद्यादयः लोटि अपि तत्र अनुवर्तन्ते खलु, एवं खलु। इदानीं मूले पश्यामः सूत्रार्थं लोडर्थः प्रैषादिः लक्ष्यते येन तस्मिन्नर्थे वर्तमानात् धातोः भविष्यति लड् वा स्यात्। तस्मिन्नर्थे वर्तमानधातोः भविष्यत्यर्थे विकल्पेन लड् भवति इति सूत्रस्य अर्थः। उदाहरणे इतोपि विषयः स्पष्टः भविष्यति। व्याख्याता उदाहरणं प्रति इङ्गितं करोति। कृष्णश्चेदिति मूले पश्यन्तु। कृष्णश्चेद्भुङ्क्ते त्वं कृष्णश्चेद्भुङ्क्ते त्वं गाश्चारय पक्षे लुट् लृटौ। व्याख्याता कथयति कृष्णभोजनकाले त्वं गाश्चारय इत्यर्थः। चारय इति लट् लकारः वर्तते, मध्यमपुरुषस्य एकवचनमस्ति, एवं खलु। कृष्णश्चेद्भुङ्क्ते त्वं गाश्चारय भुङ्क्ते भुङ्क्ते इति लट् ग्राह्यः अत्र। चारय इति तु लट् नास्ति खलु, सः तु लोट् अस्ति। भ्रान्तः आसम् अहं, दोषः जातः, परिष्कृतः। अस्तु, भुङ्क्ते इति तर्हि अत्र प्रैषादिः लक्ष्यमाणः वर्तते। तदेव कथं तद् व्याख्याता कथयति अत्र कृष्णभोजनं लोडर्थस्य गोचारणप्रैषस्य लक्षणम्। यथा वदामः खलु त्वं गवः चारणं कुर्यात्, त्वं पठेत्, तद्वत् तादृशः प्रैषः अत्र वर्तते इति भावः। परिच्छेदकमिति यावत् नाम गोचारणप्रैषस्य परिच्छेदकं कृष्णभोजनं वर्तते खलु। परिच्छेदकं नाम गोचारणकर्मणि कर्मसम्बद्धं प्रवर्तनम् इति भावः। सम्यक्। ततः कथयति अग्रे पक्षे लुट् लृटौ। व्याख्याता कथयति पक्षे लृड्लृटाव् इति कथयति कृष्णश्चेद् भोक्ता भोक्ष्यते वा, भोक्ता इति लुट्, भोक्ष्यते इति लृट्। त्वङ्गाश्चारयत्युदाहार्यं तद् मूले उदाहरणं न दत्तम्, अतः पाठकसौकर्यार्थम् अयं ग्रन्थकारः तथा अत्र उदाहरणं यच्छन् अस्ति। लडभावे अपि उदाहरणं कथयन् अस्ति। लृटः लुटः लृटश्च। अस्तु, इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना वयम् अग्रिमं सूत्रमत्र पठामः। अग्रे सूत्रं भवति लिङ्चोर्ध्वमौहूर्तिके इति। समीचीनं। सूत्रस्य तत्र पदच्छेदः आदौ द्रष्टव्यः। सूत्रे लिङ् इति प्रथमं पदं, प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं द्वितीयं पदं भवति। तृतीयं
और्ध्वमौः नैव सत्यं सत्यं लिङ्क् ऊर्ध्वमौहूर्तिके और्ध्व इति न ऊर्ध्वमौहूर्तिके इति भवति सम्यक् ऊर्ध्वमौहूर्तिक इति शब्दपरिचयः व्याख्याता स्वयमेव कारयिष्यते कथयन् अस्ति पश्यन्तु किम् ऊर्ध्वम् इति विभक्तिप्रतिरूपकम् अव्ययं समीचीनम् ऊर्ध्वं मुहूर्ताद् भवः इति विग्रहः एवं खलु मुहूर्तात् ऊर्ध्वम् ऊर्ध्वमुहूर्तम् अथवा ऊर्ध्वं मुहूर्तात् एवमपि वक्तुं शक्नुमः इति विग्रहः भवति सम्यक् केचित् तु ऊर्ध्वमिति द्वितीयान्तम् इत्यपि कथयन्ति तत्र कर्मत्वं कथं तर्हि तद्कथित अकर्मकधातुर्योगे देशः कालो भावो गन्तव्योद्ध्वा च कर्मसञ्जगति वाच्यमिति पूर्वं पठितं खलु अस्माभिः कारकेषु कथयति अकर्मकधातुभिर्योगे इति कर्मत्वादित्याहुः नाम कर्मत्वम् ऊर्ध्व इत्येतस्य वर्तते अतः प्रकृते द्वितीया भवति परन्तु व्याख्यात्रा तु अत्र ऊर्ध्वं मुहूर्तात् इति ऊर्ध्वमिति अव्ययं स्वीकृतं वर्तते विभक्तिप्रतिरूपकं भवतु अग्रे कथयति ऊर्ध्वमौहूर्तिक इति अस्तु तदेव मूले एव ऊर्ध्वमौहूर्तिक इति शब्दस्य रूपसिद्धिः उच्यमाना वर्तते व्याख्याता कथयति ऊर्ध्वमुहूर्तशब्दात् भवार्थे कालाट्ठञ् इति भावः कालाट्ठञ् इति च सूत्रम् अस्माभिः पूर्वं सुष्ठुतया पठितम् अस्त्येव सम्यक् अग्रे कथयति ननु तद्धितार्थ इत्यत्र दिक्सङ्ख्ये इत्यनुवृत्तेः इदानीं समासः खलु वक्तव्यः ठञ् इति तद्धितार्थे विवक्षिते समासः केन वक्तव्यः तद्धितप्रसङ्गः अस्ति समासः वक्तव्यश्चेत् तर्हि प्रकृते तद्धितार्थोत्तरपदसमाहारे च इति खलु वक्तव्यम् अतः तथा चेत् तेन अत्र समासः न शक्यते कुतः कथयति दिक्सङ्ख्ये इत्यनुवृत्तेः तत्र तु पूर्वपदं दिग्वाचकम् अथवा सङ्ख्यावाचकम् अपेक्षितं भवति सम्यक् कथयति दिक्सङ्ख्ये इत्यनुवृत्तेः समानाधिकरणाधिकाराच्च अपि च तद्धितार्थोत्तरपदसमाहारे च इत्यत्र सामानाधिकरण्यमपि अपेक्षितं पूर्वोत्तरपदयोः प्रकृते ऊर्ध्वं मुहूर्तात् ऊर्ध्वमिति द्वितीयान्तम् अथवा अव्ययम् अन्यत्तु तत्र मुहूर्तात् इति पञ्चम्यन्तं वर्तते सामानाधिकरण्यं नास्ति खलु यद्यत् सर्वमपि अपेक्षितम् अतः बहु किमपि प्रकृते नास्ति यत्तद्धितार्थोत्तरपदसमाहारे च इत्येतस्य कृते अपेक्षितं भवति समासश्च तेन एव वक्तव्यः क्व ऊर्ध्वमुहूर्त इत्यस्मात् ठञ् प्रत्ययः कालाट्ठञ् इत्यनेन कर्तव्यश्चेत् तद्धितार्थोत्तरपदसमाहारे च इत्यनेन एव पौर्वशालः इत्यादिवत् समासः वक्तव्यः तद्धितविषयः अस्ति इति कृत्वा सम्यक् एतत् सर्वं नाम अपेक्षितानि निमित्तानि तद्धितार्थोत्तरपदे इति सूत्रापेक्षितानि निमित्तानि प्रकृते न वर्तन्ते इति कृत्वा कथं समासः इत्यतः आह किमाह निपातनादिति एवं खलु तत्र मूले निपातनात् समासः उत्तरपदवृद्धिश्च सम्यक् कथयति पूर्वपदे आदिवृद्धिमाशङ्क्याः उत्तरपदवृद्धिश्चेति निपातनादित्यनुषज्यते नाम एतत् कार्यद्वयमपि ठञ् सति इदानीं पूर्वपदवृद्धिस्तु नास्ति परन्तु उत्तरपदवृद्धिः अपि निपातनादेव सिद्ध्यति समासोऽपि निपातनादेव सिद्ध्यति दिग्वाचकः सङ्ख्यावाचको वा ऊर्ध्वशब्दः नास्ति चेदपि एवं खलु सामानाधिकरण्यं नास्ति चेदपि एवं किल
इति विशेषः। अग्रे कथयति और्ध्वमुहूर्तिके मुहूर्ताद् ऊर्ध्वकालीने इत्यर्थः। घटीद्वयं भवति एकस्मिन् मुहूर्ते यदि वयं गणितशास्त्रं पश्यामः खलु। अतः मुहूर्तात् ऊर्ध्वकालीने, तर्हि और्ध्वमौहूर्तिके इत्यनेन किम् अपेक्षितं? मुहूर्तात् ऊर्ध्वकालीनं यद् भवति एवं खलु। मुहूर्तात् ऊर्ध्वकालीने इत्यर्थः। सम्यक्। इदञ्च लोडर्थलक्षण इत्यत्र अन्वेति। किं? मुहूर्तात् ऊर्ध्वमौहूर्तिके इति लोडर्थलक्षणे इति अत्र अन्वेति। नाम ततः तस्य अनुवर्तनं प्रकृते वर्तते इति भावः। लोडर्थलक्षणे इति अनुवर्तते विभाषा कदाकर्ह्यो इत्यतः विभाषा इत्यनुवर्तते। यावत् पुरानिपातयोर्लट् इत्यतः लट् अनुवर्तते। भविष्यति गम्यादयः इत्यतः भविष्यति इत्यनुवर्तते। धातोः प्रत्ययः परश्च इत्येते अन्ये च इतीमाः अन्याश्च अनुवृत्तयः प्रकृते भवन्ति। सम्यक्। ततः अग्रे कथयति लिङ्लिटाविति। सूत्रार्थः मूले अस्ति खलु। किम्? ऊर्ध्वमौहूर्तिके भविष्यति और्ध्वमौहूर्तिकः कः कालः अत्र विवक्षितः वर्तते। लोडर्थलक्षणे लोडर्थः कः इति पूर्वं पठितः एव अस्माभिः। प्रैषादिः वर्तमानाद्धातोः लिङ्लिटौ वा स्तः। लिङ्लकारः लिङ्लटौ लिङ्लकारः लट्लकारश्च भवति पक्षे यथा यथम् अन्ये भविष्यतः अर्थे ये लकाराः भवन्ति लुट् अपि च लृट् तेऽपि भवन्ति इति भावः। अतः चत्वारः लकाराः अत्र भविष्यन्ति। सम्यक् व्याख्यातः चाल्लट् समुच्चीयते इति भावः। वा स्तः इति पक्षे लुड् लृटौ यथा प्राप्तं भवतः इति भावः इति शेषः। एवं खलु। छन्दः इति वेदम् इति मूले सूत्रार्थः द्रष्टव्यः। किं कथयति? क्षन्तव्यम्। उदाहरणानि द्रष्टव्यानि। मुहूर्ताद् उपरि उपाध्यायः चेत् आगच्छेत्। आगच्छति, आगमिष्यति, आगन्ता वा अथ त्वं छन्दोधीष्व इति। एवं खलु। अत्र लोडर्थः वर्तते। ऊर्ध्वमौहूर्तिकः कालः वर्तते। अतः लिङ् लट् पक्षे च लृट् लुट् एते चत्वारः लकाराः अत्र भवन्ति। चत्वारि वाक्यानि अत्र भवन्ति। प्रथमं वाक्यं वदामि, अवधानेन पश्यन्तु। मुहूर्तात् उपरि उपाध्यायश्चेत् आगच्छेत् अथ छन्दः अधीष्व। नाम छन्दसः अध्ययनं कुरु उपाध्यायस्य सकाशात् इति भावः। द्वितीयं वाक्यं लटः पक्षे वदामि। मुहूर्ताद् उपरि उपाध्यायः चेत् आगच्छति त्वं छन्दोधीष्व। इदानीं लृटः पक्षे वदामि। मुहूर्तात् उपरि उपाध्यायश्चेत् आगमिष्यति त्वं छन्दोधीष्व। इदानीं लुटः पक्षे वदामि। मुहूर्तात् उपरि उपाध्यायश्चेद् आगन्ता अथ त्वं छन्दोधीष्व। एवं खलु। एवं मुहूर्तात् ऊर्ध्वं लोडर्थलक्षणे गम्यमाने अस्माभिः एवं चतुर्णां लकाराणां प्रयोगः कर्तुं शक्यः इति भावः। एवं खलु इति अस्ति कश्चन विशेषः अत्रत्यः एतत् सूत्रगतः। व्याख्याता अग्रे कथयति इति तृतीयस्य तृतीये भविष्यतीत्यधिकारस्थाः लविधयः। भविष्यति इत्येतस्मिन् अर्थे केचन लविधयः अत्र उक्ताः। समीचीनम्। अग्रे कथयति
अथास्मिन्नेव तृतीयपादे एतावता अस्माभिः लिङ्चोर्ध्वमहोदिति तृतीयाध्यायस्य तृतीयपादस्य नवमं सूत्रं यावत् सूत्राणि पठितानि। अथ अस्मिन्नेव तृतीये पादे कतिपयान् विधीन् अन्यान् विशिष्टान् विधीन् कथयति अधुना ग्रन्थकारः। तत्र अग्रिमं सूत्रम् अधुना पठनीयं वर्तते। साक्षात् लिङ्चोर्ध्वमौहूर्तिके इत्येतस्मात् परतः विद्यमानम् अव्यवहितं सूत्रमिदं नास्ति। इदं तु तस्मिन्नेव पादे 31उत्तरशततमं सूत्रम् अधुना अग्रे अस्ति। सम्यक् व्याख्याता इङ्गितं करोति। वर्तमानसामीप्ये मूले समग्रं सूत्रं पठामः। वर्तमानसामीप्ये वर्तमानवद्वा एवं खलु। तत्र व्याख्याता कथयति स्वार्थेषु इति मूले पश्यामः चेत् समीपमेव सामीप्यं नाम वर्तमानसामीप्ये इति सप्तम्यन्तं पदं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। वर्तमानवत् इति अव्ययपदं भवति द्वितीयम्। एवं खलु। वत्करणमस्ति तर्हि निश्चयेन अतिदेशः अस्ति इति अवगन्तव्यं। वा इति अव्ययपदम् अस्ति। सम्यक्। तत्र सामीप्य नाम वर्तमानसामीप्ये इत्यत्र सामीप्य इति यत् पदं वर्तते तत्र श्यञ् कथं सिद्ध्यति नाम तस्य तत्र कः तद्धितान्तः प्रत्ययः एतद् ज्ञातव्यं भवति। नाम कदाचित् एवं न शङ्कनीयम् अत्र लकारार्थे तद्धितचर्चा कुतः इति चेत् तद्धितप्रत्ययं गृहीत्वा यदा पदस्य अर्थः ज्ञातः भविष्यति तदैव सूत्रार्थः स्फुटः भविष्यति। एवं खलु। अतः कथयति समीपमेव सामीप्यं स्वार्थेषु इति मूले उक्तं खलु। कथयति अस्मादेव निर्देशात् चतुर्वर्णादेः आकृतिगणत्वाद्वा इति भावः। नाम अस्मादेव निर्देशात् अत्र स्वार्थेष्यै प्रत्ययः अथवा चतुर्वर्णादीनाम् इति वक्तव्यम् इति अवान्तरगणः अस्ति खलु तत्र ब्राह्मणादिषु। अतः श्यञ् प्रत्ययः चतुर्वर्णादिगणस्य आकृतिगणत्वाद्वा अत्र वक्तव्यः इति भावः इति अत्र सामीप्यशब्दस्य अर्थः बोध्यते। नाम समीपम् इत्येव अर्थः न तु विशेषेण कश्चन भिन्नः अर्थः प्रकृते वर्तते इति भावः। समीचीनं। ततः समीपस्य वर्तमानस्य सामीप्यं वर्तमानसामीप्यं तस्मिन् वर्तमानसामीप्ये इति प्रथमस्य पदस्य अर्थः अत्र ज्ञेयः। सम्यक्। ततः अग्रे कथयति तृतीयस्य द्वितीये इदानीं वर्तमानवत् इत्येतस्य विशिष्टः अर्थः अत्र वर्तते अवगन्तव्यः। सम्यक्। तत्र तृतीयाध्यायस्य द्वितीयपादस्य 23अधिकशततमं सूत्रं भवति किं वर्तमाने लट् एवं खलु। ततः आरभ्य कथयति इत्यारभ्य आपादसमाप्तेः नाम तृतीयाध्यायस्य द्वितीयपादस्य अन्तिमं सूत्रं यावत् किं सूत्रमस्ति मतिबुद्धिपूजार्थेभ्यश्च इति उणादयो बहुलम् इति तृतीयपादादिमसूत्रात् प्राग् वर्तमानाधिकारः। सम्यक्। वर्तमाने लट् इत्यतः वर्तमाने इति पादसमाप्तिं यावत् अनुवर्तते। एवं खलु। तत्र
लटश्चतुर्शानचापप्रथमासमानाधिकरणसम्बोधने च लक्षणहेतोः क्रियायाः तौ सत्पुङ्गयोः शानन् इत्यादिकं सर्वमपि पादसमाप्तिं यावत् तत्सर्वमपि वर्तमाने विहितं वर्तते। सम्यक् कथयति तस्मिन्नधिकारे सूत्रार्थं सरलतया कथयन्नस्ति। पश्यन्तु, मूलेपि तत् कथयन्नेव अस्ति, परन्तु व्याख्याता इतोपि सरलतया कथयन्नस्ति। तस्मिन्नधिकारे येन विशेषणेन याभ्यः प्रकृतिभ्यः, नाम विशेषणेन नाम येन निमित्तेन उपाधिना याभ्यः प्रकृतिभ्यः वर्तमाने प्रत्ययाः विहिताः, ते सर्वे तेनैव विशेषणेन ताभ्यः प्रकृतिभ्यः वर्तमानसमीपकाले भूते भविष्यति च वा भवन्ति इत्यर्थः। इतोपि सरलतया कथयामि चेत् वर्तमाने लट् इत्यतः आरभ्य तत्र मतिबुद्धिपूजार्थेभ्यश्च इति पादस्य अन्तिमं सूत्रं यावत् येभ्यः शब्देभ्यः नाम यस्मिन् अर्थविशेषे तत्र याभ्यः प्रकृतिभ्यः वर्तमाने ये प्रत्ययाः विहिताः वर्तन्ते तेनैव विशेषणेन ताभ्यः प्रकृतिभ्यः वर्तमानसमीपकाले भूते वर्तमानसमीपकाले भविष्यति च तत्र प्रत्ययः भवति, प्रत्ययाः भवन्ति इति भावः। वर्तमानस्य समीपस्थः भूतकालो वा वर्तमानस्य समीपस्थः एव भविष्यत्कालो वा तद् इतोपि विस्तरेण सूत्रार्थे स्फुटीभविष्यति। एवं खलु मूले अयं सूत्रार्थः उक्तः अस्ति, तद् मूलेपि सरलतैव उक्तमस्ति, द्रष्टुं शक्यते। कथयति वर्तमाने लट् इत्यारभ्य उणादयो बहुलम् इति यावत् येन उपाधिना प्रत्ययाः उक्ताः, पश्यन्तु, नाम येन निमित्तविशेषेण प्रत्ययाः उक्ताः ते तथैव वर्तमानसमीपे भूते भविष्यति च वा स्युः। नाम वर्तमानसमीपस्थः यः भूतकालः तस्मिन्नर्थे, वर्तमानसमीपस्थः च यः भविष्यत्कालः तस्मिन्नर्थे वा स्युः, विकल्पेन भवन्ति। पक्षे यथा यथं भूतकाले ये अन्ये लकाराः विहिताः तेऽपि भवन्ति पक्षे, भविष्यत्काले च तत्र अन्ये लकाराः ये विहिताः वर्तन्ते तेऽपि भवन्ति। एवं खलु इति सूत्रस्य अर्थः। पूर्णतया रहस्यविमोचनं तु तत्र नाम उदाहरणदर्शनवेलायां भविष्यति। सम्यक् तत्र कथयति कदा आगतोऽसि इत्यागतं प्रति प्रश्नः। मूले पश्यन्तु, कदा आगतोऽसि, यः आगतवान् अस्ति तं प्रति अयं प्रश्नः, कदा आगतवान् अस्ति इत्यर्थः। अयमागच्छामि इत्युत्तरं मूले पश्यन्तु, अयम् आगच्छामि इति उत्तरं भवति। सम्यक्, तर्हि प्रकृते वर्तमानसमीपस्थः भूतकालः वर्तते, नाम अधुनैव सः आगतः वर्तते। एवं खलु कथयति व्याख्याता, अव्यवहितपूर्वकाले आगतवान् अस्मि इत्यर्थः। अधुनैव आगतवान् अस्मि, विलम्बः न जातः, आगत्य स्थितः एव अस्मि तावदेव। तदेव कथयति अग्रे वर्तमानसमीपकाले भूते लट् इति। वर्तमानसमीपकालार्थे वर्तमानसमीपकालस्थः यः भूतः तदर्थे अयं लट् अत्र अस्ति इति भावः। वर्तमानसमीपे वर्तमानवत्, वर्तमाने लट् खलु विहितः, अतः सः अत्र भवति इति भावः।
वर्तमानसमीपभूतकाले अपि सः लट् भवति इति भावः। कथयति अग्रे, अयम् इत्यनेन आगमनकालीनं प्रस्वेदपरिकरबन्धादियुक्तं रूपं निर्दिश्यते। इदानीम् आगमनं सूचयितुम्। अधुनैव यः आगतवान् अस्ति तस्य शरीरे प्रस्वेदः भवति खलु। प्रस्वेदेन परिकरबन्धादियुक्तं रूपं न प्रस्वेदपरिकरबन्धः तस्य शरीरे दृश्यते। परिकरशब्दस्य बहवः अर्थाः भवन्ति। परिवारः, वृन्दः, प्रगाढगात्रिकाबन्धः। नाम अस्माकं यदा वयं कुतश्चित् चलित्वा आगताः भवामः, प्राप्ताः भवामः, तदा शरीरं कदाचित् घर्मकालः चेत् स्वेदयुक्तमपि भवति, प्रगाढस्वेदः अपि भवति। अपि च शरीरस्य किञ्चित् नाम प्रतिस्पन्दः भिन्नः भवति, ज्ञायते, दृष्ट्वैव ज्ञायते। अधुनैव आगतः अस्ति, अधुनैव प्राप्तः अस्ति। यदा चिरं क्वचित् स्थिताः भवामः, गमनागमनं न कृतं भवति, तदा शरीरस्य किञ्चित् आकृतिः अथवा दर्शनेनैव ज्ञायते, आम् एषः सद्यः एतावता अत्रैव उपविष्टः अस्ति बहोः कालात्। कुतश्चिदागतः चेत् श्वासवेगः स्यात्, अथवा स्वेदः स्यात्, अथवा शरीरेण किमपि ज्ञाप्यते, आम् एषः अधुनैव आगतः अस्ति इति अत्र भावः वर्तते। प्रस्वेदपरिकरबन्धादियुक्तं रूपं निर्दिश्यते, अथवा प्रस्वेदपरिकरबन्धत्वम् इत्यस्य अयमभिप्रायः। तच्च अयम् इति शब्देन अत्र निवेश्यते। यद्यपि अयम् इति प्रयोक्तव्यम् एव इति सूत्रेण नोच्यमानं वर्तते। सूत्रेण तु वर्तमानवद्भावः नाम अयम् अतिदेशविशेषः अत्र क्रियमाणः अस्ति, तावदेव। एवं खलु। तथापि प्रकृते समीपस्थभूतकालस्य द्योतनाय प्रयोगपरिपाठी एषः वर्तते। तत्र अयम् इति प्रयुज्यते इति भावः। सम्यक्। आगमम्, अयम् आगमं कथयति वर्तमानवत्वाभावे, नाम एतत् सूत्रेण वर्तमानसामीप्य वर्तमानवद्वा यस्मिन् पक्षे वर्तमानवद्भावः नोच्येत तस्मिन् वा तु तत्र तु भूते लुङ् भवति इति भावः। अपि च वर्तमानसमीपस्थे भूते भविष्यति च इति अर्थः अपि अत्र अनुवृत्त्या एव खलु लब्धः स्यात्। तथा न, वर्तमानसामीप्ये इत्यनेनैव लब्धः वस्तुतः। यथा वर्तमानसामीप्येन विशेषेण भूतकालः एव वर्तमानसमीपस्थः भूतकाल एव विवक्षितः एव सूत्रे उक्तः इति नास्ति खलु। अथवा समीपस्थः भविष्यत्काल एव अत्र उक्तः वर्तते इत्यपि नास्ति। अत्र तु कामचारः वर्तते अस्मिन् विषये, नाम सामीप्यस्य ग्रहणे। अव्यवहितः समीपस्थः भूतोऽपि गृहीतुं शक्यः, अव्यवहितः समीपस्थः भविष्यदपि स्वीकर्तुं शक्यः। अतः अयमर्थः अत्र उपलब्धो भवति। एवं खलु। अग्रे कथयति कदा गमिष्यसीति गमनात् प्राक् प्रश्ने एष गच्छामि इत्युत्तरम्। कदा गमिष्यसि, इदानीम् अव्यवहित समीपस्थ भविष्यतः सन्दर्भे अपि वर्तमानवद्भावः भवति। तस्य उदाहरणम् उच्यमानं वर्तते। तत्र प्रश्नः कदा गमिष्यसि कथयति इति गमनात् प्राक् प्रश्ने एष गच्छामि इत्युत्तरम् कथयति अव्यवहितोत्तरकाले गमिष्यामि इत्यर्थः। अधुनैव गमनाय सिद्धोऽस्मि, मध्ये कालः नापेक्षितः, प्रस्थित इव। सम्यक्। अतः तत्र वर्तमानवद्भावद्वारा लटः प्रयोगः क्रियते, एष गच्छामि इति। पक्षे वर्तमानवद्भावः यत्र न भवति तत्र
लृटः अपि प्रयोगः भवति। व्याख्याता कथयति एष इति तु अयम् इति वद व्याख्यः, नाम अयम् इत्येतस्य यथा अव्यवहित भूतकालद्योतनाय प्रयोगः कृतः, तद्वत् प्रकृतेपि एष इत्येतस्य अव्यवहित भविष्यत्कालस्य द्योतनाय प्रयोगः कृतः वर्तते इति भावः। कथयति वर्तमानकालसमीपे भविष्यति लट्, तदुक्तमेव अग्रे। गमिष्यामि वेति मूले उक्तमस्ति गमिष्यामि वा, एवं खलु कथयति। वर्तमानवत्वाभावे भविष्यति लृट्, नाम यस्मिन् पक्षे वर्तमानवद्भावः न भवति तत्र लृट् अत्र भवति इति भावः। सम्यक्। ततः अग्रिमं सूत्रं पश्यामः। अस्मिन् सूत्रे एतावानेव विशेषः अत्र प्रवृत्तः अभूत्। सूत्रं वर्तते आशंसायां भूतवच्च इति। अव्यवहितं साक्षात् अग्रिमं सूत्रं भवति अष्टाध्याय्यामिदम्। एतेन भूतवद्भावः क्रियते, वर्तमानवद्भावोऽपि क्रियते, भूतवद्भावोऽपि क्रियते, तद् ज्ञास्यते। आशंसायाम् इति सप्तमी विभक्तेः एकवचनान्तम् इदं पदं भवति। भूतवत् इति अव्ययपदं भवति। सम्यक्। च इत्यपि अव्ययपदं भवति। समीचीनं। प्रकृते वर्तमानसामीप्यवर्तमानवद्वा इत्यतः वर्तमानवत् वा इति अनुवर्तते। व्याख्याता कथयति न अनुवर्तते, मूले कथयति पश्यन्तु वर्तमानसामीप्ये इति न अनुवर्तते। व्याख्याता कथयति अत्र व्याख्यानमेव शरणं, नाम प्रयोगाः तथा सन्ति, प्रयोगं लक्ष्यीकृत्यैव एतादृशं व्याख्यानम् अत्र क्रियते इति भावः। एवं खलु। ततः अग्रे कथयति नाम आशंसा नाम का इति व्याख्याता अस्माकं कृते बोधयन् अस्ति। ततः सूत्रार्थः अपि वक्ष्यते। अप्राप्तस्य प्रियस्य प्राप्ति इच्छा आशंसा। प्रियं किमपि अस्ति, प्राप्तुमिष्यते, एतावता न प्राप्तं वर्तते, परन्तु तादृशस्य अप्राप्तस्य कस्यचित् प्रियस्य प्राप्ति इच्छा आशंसा भवति। सा च भविष्यद्विषयैव। एवं खलु। प्राप्तं चेत् तर्हि तत्र किं भविष्यं? प्राप्तं चेत् तर्हि तु सम्पन्नं, भूते गतं तद्, अथवा प्राप्यमाणमस्ति वर्तमानं वा वक्तुं शक्यते। परन्तु आशंसा यदि अस्ति, प्राप्तेः इच्छा यदि अस्ति, सा तु भविष्यद्विषया एव भवति सर्वदा। यतः प्राप्तिः यदि जाता, जायमाना वा वर्तते, तदा तु तत्र आशंसैव न भवति खलु। यतः प्राप्तेः इच्छा अस्ति, प्राप्तिः यदि जाता तर्हि का प्राप्तिः? नाम प्राप्तिः सम्पन्ना इति भावः, नाम तादृशी इच्छा भविष्यद्विषयैव भवति इति भावः। भूते इच्छा विरहा, भूते तु इच्छा न भवति खलु। इच्छा सर्वदापि भविष्यत्सम्बद्धा एव भवति। मम सविधे तद्भवतु, तद्भवतु, एतद्भवतु इति सर्वं भविष्ये एव इच्छायाः सम्बन्धः भवति इति भावः। समीचीनम्। ततः अग्रे कथयति तदाह भविष्यत्काले इति सूत्रार्थः अग्रे उच्यमानः वर्तते। सूत्रार्थं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ती चणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च लकारार्थप्रकरणस्यास्य अस्माकं क्रमे एषः तृतीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।